Paniniya Vyakaranam from Pujya Swamiji. Every day he used to come from Coimbatore and attend the class, special class for them by Swamiji. A very great Vedic Pandit. He is running a Veda Patachala. Now it is running in Perur near Coimbatore. And he has sent his teachers and students here to give a demonstration of various ways of chanting mantras. We know only one way of chanting. We know only one way of chanting. And you will see here how many ways it can be chanted. Because the mantras are chanted in so many ways, there cannot be any interpolation of mantras. If a word is added to the Veda, it has to be added in all these various types of chanting. That is impossible. And these are all very complicated methods. As it progresses further, it will be a complicated chanting. You chant one first word, then second word, and third word. Then you chant in reverse. Third word, second word, first word. Again you go first, second, third. Then take the next word. Second word, third word, fourth word. Come back and go. Like this, every word is taken. You go forward and backward and forward. Like this, every word is taken and is called the last complicated pata. It's called Ghanapata. You will see that they are going to take Trayambaka mantra for this purpose, and we will all listen with attention. One more is there. As I said in the class, they will also do the chanting of Varnakrama, which includes the characteristics of every Varna that I have taken. Devi Vag. Devi Vag. Devi Vag is the words they will take, and Devi Vag they will do Varnakrama. गजाननाय नमः श्री महासरस्वत्यै नमः श्री गुरुभ्यो नमः मूकं करोति वाचालं पङ्कुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं परमानन्दमाधवा ॐ वाग्यज्ञेन कल्पताम् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकमिति त्र्यम्बकं यजामहे सुगन्धिमिति सुगन्धिं पुष्टिवर्धनमिति पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योः मुक्षीय माम् अमृतात् त्र्यम्बकं यजामहे त्र्यम्बकमिति त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् सुगन्धिमिति सुगन्धिं पुष्टिवर्धनमिति पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीय
मुक्षीयमा मामृतात् अमृतादित्यमृतात् त्र्यम्बकं यजामहे यजामहे त्र्यम्बकं त्र्यम्बकं यजामहे त्र्यम्बकमिति त्र्यम्बकं यजामहे सुगन्धिगो सुगन्धिं यजामहे यजामहे सुगन्धिं सुगन्धिं पुष्टिवर्धनं पुष्टिवर्धनगो सुगन्धिं पुष्टिवर्धनम् सुगन्धिमिति सुगन्धिं पुष्टिवर्धनमिति पुष्टिवर्धनम् उर्वारुकमिवेवोर्वारुकमुर्वारुकमिव इव बन्धनान् बन्धनादिवेव बन्धनात् बन्धनान् मृत्योर्मृत्योर्बन्धनाद् बन्धनान् मृत्योः मृत्योर्मुक्षीय मुक्षीय मृत्योर्मृत्योर्मुक्षीय मुक्षीय मा मुक्षीय मुक्षीय मामृतादमृतान् मामृतात् अमृतादित्यमृतात् त्र्यम्बकं यजामहे यजामहे त्र्यम्बकं त्र्यम्बकं यजामहे सुगन्धिगो सुगन्धिं यजामहे त्र्यम्बकं त्र्यम्बकं यजामहे सुगन्धिं त्र्यम्बकमिति त्र्यम्बकम् यजामहे सुगन्धिगो सुगन्धिं यजामहे यजामहे सुगन्धिं पुष्टिवर्धनं पुष्टिवर्धनगो सुगन्धिं यजामहे यजामहे सुगन्धिं पुष्टिवर्धनम् सुगन्धिं पुष्टिवर्धनं पुष्टिवर्धनगो सुगन्धिं पुष्टिवर्धनम् सुगन्धिमिति सुगन्धिं पुष्टिवर्धनमिति पुष्टिवर्धनम् उर्वारुकमिवेवोर्वारुकमुर्वारुकमिव बन्धनाद् बन्धनादिवोर्वारुकमुर्वारुकमिव बन्धनात् इव बन्धनाद् बन्धनादिवेव बन्धनान् मृत्योर्मृत्योर्बन्धनादिवेव बन्धनान् मृत्योः बन्धनान् मृत्योर्मृत्योर्बन्धनाद् बन्धनान् मृत्योर्मुक्षीय मुक्षीय मृत्योर्बन्धनाद् बन्धनान् मृत्योर्मुक्षीय मृत्योर्मुक्षीय मुक्षीय मृत्योर्मृत्योर्मुक्षीय मुक्षीय मृत्योर्मृत्योर्मुक्षीय मुक्षीय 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 मामृतादमृतान् मुक्षीय मुक्षीय मामृतात् मामृतादमृतान् मामृतात् अमृतादित्यमृतात् जुष्टो वाचो भूया संजुष्टो वाचस्पतये देवि वाक् ॐ श्रीवासुदेवं वरदं प्रणम्य श्रीमद्गणेशं वचसाञ्च देवीं शिक्षां प्रवक्ष्ये श्रुतिकारणाङ्गं सुबोधकं लक्षणशीर्षभूषाम् देवि वाक् दकार एकार बकार इकार बकार आकार ककाराः देवि वाक् दकारोदात्त एकार बकाराल्पतरप्रयत्नतैरो व्यञ्जनस्वरित इकार बकार प्रचय आकार ककाराः देवि वाक् अर्धमात्रिकदकार द्विमात्रिकोदात्त एकार अणुमात्रिक विराम अर्धमात्रिकवकार एकमात्रिकल्पतरप्रयत्नतैरो व्यञ्जनस्वरित इकार अणुमात्रिक विराम अर्धमात्रिकवकार द्विमात्रिक प्रचय आकार अणुमात्रिक विराम
अर्धमात्रिककार अर्धचान्तत्रिमात्रिकविरामाः देवि वाक् अर्धमात्रिकपराङ्गभूतदकार द्विमात्रिकोदात्त एकार अणुमात्रिकविराम अर्धमात्रिकपराङ्गभूतवकार एकमात्रिकाल्पतरप्रयत्नतैरो व्यञ्जनस्वरित इकार अणुमात्रिकविराम अर्धमात्रिकपराङ्गभूतवकार द्विमात्रिकप्रचय आकार अणुमात्रिकविराम अर्धमात्रिकपूर्वाङ्गभूतककार अर्धर्चान्तत्रिमात्रिकविरामाः देवि वाक् संवृतकण्ठोत्थितसंवारघोषाल्पप्राणाख्यबाह्यप्रयत्नसहितनादध्वनिजनित उत्तरदन्तमूलाधो भागस्थानजिह्वाग्रकरणस्पृष्टप्रयत्नार्धमात्रिकपराङ्गभूत भूमिदेवताकक्षत्रियजातिकदकार संवृतकण्ठोत्थितसंवाराख्यबाह्यप्रयत्नसहितनादध्वनिजनित उपसंहृततरहनुसहितानुष्ठानेशत्सन्निकृष्टौष्ठसहितजिह्वामध्यकरणविवृतप्रयत्नद्विमात्रिका भूमिदेवताक ब्राह्मणजाति सत्त्वगुणसहित तर्जन्यङ्गुलिमध्यरेखा न्यासयोग्या शरीरायामश्लक्ष्मीकृतगलविलविनिःसृत परुषध्वनिकाचारुततुल्यगान्धारस्वरहेतुभूता मूर्धस्थानोत्पन्नोदात्तस्वरगुणक वायुदेवताक ब्राह्मणजातिक सव्यञ्जन एकार अणुमात्रिकविराम संवृतकण्ठोत्थितसंवारघोषाल्पप्राणाख्यबाह्यप्रयत्नसहितनादध्वनिजनित उत्तरदन्ताग्रस्थानाधरोष्ठान्तकरणेशस्पृष्टप्रयत्नार्धमात्रिकपराङ्गभूत चन्द्रदेवताक वैश्यजातिकवकार संवृतकण्ठोत्थितसंवाराख्यबाह्यप्रयत्नसहितनादध्वनिजनित तालुस्थानात्युपसंहृतकल्पौष्ठसहितजिह्वामध्यकरणविवृतप्रयत्नैकमात्रिका चन्द्रदेवताक वैश्यजातिरजोगुणसहितानामिकाङ्गुल्यन्त्यरेखान्यासयोग्या उच्चैष्ठ्वनीचैष्ठ्वधर्मद्वयसमाहृतिजनित तदाश्रय विजातीय हयहेषातुल्यदैवतस्वरहेतुभूत कर्णमूलस्थानोत्पन्नाल्पतरप्रयत्नतैरो व्यञ्जनस्वरितस्वरगुणक अग्निदेवताक ब्राह्मणजातिक इकार अणुमात्रिकविराम संवृतकण्ठोत्थितसंवारघोषाल्पप्राणाख्यबाह्यप्रयत्नसहितनादध्वनिजनित उत्तरदन्ताग्रस्थानाधरोष्ठान्तकरणेशस्पृष्टप्रयत्नार्धमात्रिकपराङ्गभूत चन्द्रदेवताक वैश्यजातिकवकार संवृतकण्ठोत्थितसंवाराख्यबाह्यप्रयत्नसहितनादध्वनिजनित अतिव्यस्तकल्पहनुस्थान तथा भूतौष्ठकरणविवृतप्रयत्नद्विमात्रिका सूर्यदेवताक शूद्रजातितमो गुणसहित मध्यमाङ्गुलिमध्यरेखा न्यासयोग्या उच्चकल्पतद्विलक्षण क्रौञ्चक्वणनतुल्य मध्यमस्वरहेतुभूत सर्वास्य स्थानोत्पन्न प्रचयस्वरगुणक वायुदेवताक ब्राह्मणजात्याकार अणुमात्रिकविराम विवृतकण्ठोत्थितविवाराघोषाल्पप्राणाख्यबाह्यप्रयत्नविशिष्टश्वासध्वनिजनित हनोमूलस्थानजिह्वामूलकरणस्पृष्टप्रयत्नार्धमात्रिकपूर्वाङ्गभूत वायुदेवताक ब्राह्मणजातिक ककार अर्धर्चान्तत्रिमात्रिकविरामाः देवि वाक् जुष्टो वाचो भूया संजुष्टो वाचस्पतये देवि वाक् यद्वाचो मधुमत्तस्मिन्माधा स्वाहा सरस्वत्यै योजोपेन्द्रेशमूर्त्या रचयति जगतां सृष्टिरक्षाविनाशान् यस्य स्तोतुं गुणोद्घानवयवमिलितानेष ते सर्ववेदाः
दीयन्ते येन नाम स्वमचलमनसा चिन्तयद्भ्यः पुमर्थाः तं वन्दे कार्तिकेयद्विपमुखगिरिजावेष्टितं व्योमकेशम् हरिः ओम्। गणानां त्वा गणानां गणानां त्वा गणपतिं गणपतिं त्वा गणानां गणानां त्वा गणपतिं त्वा गणपतिगो हवामहे हवामहे गणपतिं त्वा गणपतिगो हवामहे गणपतिगो हवामहे हवामहे गणपतिं गणपतिगो हवामहे कविं कविगो हवामहे गणपतिं गणपतिगो हवामहे कविं गणपतिमिति गणपतिं हवामहे कविं कविगो हवामहे हवामहे कविं कवीनां कविगो हवामहे हवामहे कविं कवीनामुपमश्रवस्तमं उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणां ब्रह्मणां ज्येष्ठराजं ब्रह्मणः ज्येष्ठराजमिति ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते पते ब्रह्मणां ब्रह्मणस्पते पते ब्रह्मणस्पत आपते ब्रह्मणस्पत पते पत आनो न आपते पत आनः आनो न आनः शृण्वन् आनः शृण्वन् न शृण्वन्नो न शृण्वन्नोतिभिरोतिभिः शृण्वन्नो न शृण्वन्नोतिभिः शृण्वन्नोतिभिरोतिभिः शृण्वन्नोतिभिः सीदोतिभिः शृण्वन्नोतिभिः सीद ओतिभिः सीदोतिभिरोतिभिः सीदसादनगो सीदोतिभिरोतिभिः सीदसादनम् ओतिभिरित्योतिभिः सीदसादनगो सीदसादनम् सादनमिति सादनम् गणानां त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् ॐ श्री महागणपतये नमः।